अथ अष्टमूर्तिस्तोत्रम् ध्यानम् ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलांगं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतममरगणैर्व्याकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् ईशावास्यमिदं सर्वं चक्षुस्तुल्यो अजायत इति श्रुतिरुवाचातो महादेवः परापरः अष्टमूर्तेरसौ सूर्यो मूर्तित्वे परिकल्पितः नेत्रत्रिलोचनस्यैकमसौ सूर्यस्तदाश्रितः यस्य भासा सर्वमिदं विभातीति श्रुतिरिमे तमेव भान्तमीशानम् अनुभान्ति खगादयः ईशानः सर्वविद्यानां भूतानां चेति च श्रुतेः वेदादीनाप्यधीशस्स ब्रह्माकैर्न पूज्यते यस्य संहारकाले तु न किञ्चित् अवशिष्यते सृष्टिकाले पुनः सर्वं स एकसृजति प्रभुः सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् इति श्रुतिर्महादेवश्रेष्ठोर्य सकलाश्रितः विश्वं भूतं भवद्भव्यं सर्वं रुद्रात्मकं श्रुतं मृत्युञ्जयस्तारकोतस्स यज्ञस्य प्रसाधनः विषमाक्षोऽपि समदृक्स शिवोऽपि शिवस्स च वृषसंस्थोऽप्यतिवृषो गुणात्माप्यगुणोमलः निदाज्ञामुद्वहन्त्यत्र शिरसा सा सुरासुराः अन्नं वातो वृष इति शवो यस्य स विश्वपाः भिषक्तमं त्वाभिषजां शृणोमीति श्रुतेरयं स्वभक्तसंसारमः रोगहर्तापि शङ्करः इत्यष्टमूर्तिस्तोत्रं सम्पूर्णम्।